स्वागतम शुभ स्वागतम सर्वेभ्यः छात्रेभ्यः संस्कृतं स्वागतम। प्रिय छात्राः, अद्य षष्ठकक्षायां वयं पुनरावृत्तिं सम्पादयामः। षष्ठपाठः समुद्रतटः इति पाठस्य पुनरावृत्तिं सम्पादयामः। My dear students, today we are going to have the revision of the sixth lesson, Samudra Tataha. First of all, I will ask you one by one to read the lesson, and in between I will be asking you the questions as well as according to the examination pattern. Here we start. First paragraph is shown in front of you. Now, Satvik Shaurya, please read the first paragraph. Satvik Shaurya, पठतु भो। सर he left the meeting. सः नास्ति, अस्तु। परास्य पठतु। एषः समुद्रतटः। अत्र जनाः पर्यटनाय आगच्छन्ति। केचन तर्यण्डकः क्रीडन्ति। तरङ्गैः क्रीडन्ति। केचन च नौकाभिः जलविहारं कुर्वन्ति। तेषु केचन कन्दुकेन क्रीडन्ति। बालिकाः च भालुकाभिः बालिकागृहं रचयन्ति। मध्ये मध्ये सर्वविध pronunciation of this तरङ्गाः बालगृहं प्रवाहयन्ति। एषा क्रीडा प्रचलति एव। समुद्रतटः न केवलं पर्यटनस्थानानि, अत्र मत्स्यजीविनः चलयन्ति। मत्स्यजीविनः अस्तु। इदानीम् एकैकशः प्रश्नं पृच्छामि। पृथ्वी, जनाः किमर्थम् आगच्छन्ति? जनाः किमर्थम् आगच्छन्ति? सर पर्यटनाय सर। Whomever I ask, he will only will answer. Others will not answer. Sir, that time you told no, sir, my mic not working, sir. Please tell me again to read, sir. Once a chance over means you should keep quiet. पृथ्वी वदतु, जनाः किमर्थम् आगच्छन्ति? पर्यटनाय आगच्छन्ति। उत्तमम्। इदानीम् अनन्तरप्रश्नः अस्ति। सात्विक बन्निगिडद्, केचन कैः क्रीडन्ति? Sir, I tell sir, Satvik, sorry. Satvik Bannigidad, he is also intelligent boy only. Everybody is a good boy. He can answer. Sir, I can tell. Wait. Satvik Bannigidad nasti? Vadatu Kumari. केचन कन्दुकेन क्रीडन्ति। अस्तु, समीचीनम्। जनाः अथर्व, क्वेश्चन टू नौ अथर्व, जनाः काभिः जलविहारं कुर्वन्ति? सर जनाः नौकाभिः जलविहारं कुर्वन्ति। अतीव शोभनं, वेरी गुड, ब्यूटिफुल, उत्तमम्। अनन्तर प्रश्नः अस्ति। ईशान, बालकाः बालिकाः किं कुर्वन्ति? ईशानः उत्तरं वदतु। बालिकाः बालकाः च किं कुर्वन्ति? मिहिर राव वदतु भोः। सर बालकाः बालिकाः बालिकागृहं रचयन्ति। उत्तमं, बालकागृहं रचयन्ति, समीचीनम्। अनन्तर प्रश्नः मानवेन्द्र झा, बालुकागृहं
के प्रवाहयन्ति बालुका गृहं के प्रवाहयन्ति मानवेंद्र झा नास्ति कः उत्तरं वदति एनीबडी Sir, can you please again ask? Yes, sir. Please one time again. बालुका गृहं के प्रवाहयन्ति Sir, Kumari was just telling in between, sir. Please tell once again. Kumari is telling in between. ओके बालुका गृहं के प्रवाहयन्ति Sir, Tarangaha. तरंगाः उत्तमं तरंगाः बालुका गृहं प्रवाहयन्ति समीचीनं Sir, आम् Baluka बालुका गृहं तरंगाः प्रवाहयन्ति समीचीनम् इदानीं प्रश्नः अस्ति रत्नेश समुद्रतटे के स्वजीविकां चालयन्ति समुद्रतटे के स्वजीविकां चालयन्ति रत्नेश नरवारिया नास्ति वा? Sir, can't understand the question, sir. हाँ listen carefully Sir, please can you explain in English, sir, that one? समुद्रः इत्यस्य पर्यायपदं किम् समुद्रः इत्यस्य पर्यायपदं किम् What is the synonym of samudra समानार्थकपदं समुद्रः anybody Sir, shall I? वदतु Sarovara. नास्ति सरोवरः मीन्स पॉन्ड समुद्रः समुद्रः सागरः प्लीज नोट डाउन समुद्रः सागरः जनाः इत्यस्य पर्यायपदं किम् जनाः people. हाँ संस्कृते in your class one name is there Jhaji which Jha is there Manvendra Jha. हाँ जनाः नाम मानवाः मनुष्याः अस्तु तरंगः इत्यस्य पर्यायपदं किम् Sir, Prajaha will also come, sir. What? प्रजाः समीचीनं Praja. प्रजाः मानवाः मनुष्याः नराः समीचीनं तरंगाः इत्यस्य पर्यायपदं तरंगः प्लीज नोट डाउन वीचिः वीचि Sir, please can you tell once again, sir? वीचिः वीचिः जलम् इत्यस्य पर्यायपदं किम् जलम् जलम् इत्यस्य पर्यायपदं किम् लिखन्तु जलं नीरम् उदकम् जलं नीरम् udakam salilam these are all the paryaya padas of jalam jalam water Sir, Kikelam, Phayav, are they also synonyms for water? jalam what else Sir, Kikelam. kikelam no jalam udakam salilam Amritam. huh? Amritam, sir.
Amrutam is nectar. Piyusham amrutam. That is different. Okay. Hmm. Thank you. Very good. Huh. All of you know what is meaning of Kandukam? Kandukam means ball. Tarangini means, my dear, Tarangini means nadi, not samudra. Ah. Baluka. Baluka ityasya paryaya padam kim? Please note down. Baluka. Sikata. Please note down. Sikata. Pulinam. Sikata. Pulinam is the synonym for baluka. Gruham ityasya paryaya padam. Gruham. Can anybody? House. House. Sir, home. Sadanam. That house. Sadanam. Niketanam. Ketanam. These are all the synonyms of the gruham. Gruham, Sadanam, Ketanam, Niketanam. Sir, calendar. Next. Matsya. Matsya means fish. Matsya ityasya paryaya padam. Matsya ityasya paryaya padam. Meenaha. Matsyaha. सर मीनः Meenam. means मछली. Meenam. Sir, Jalaji. Yes sir. Yes. Next. Ha. Mihir Rao. Patatu bo. Idanim. Yes. Sir, next para I will read, sir. Ah. अस्माकं देशः अस्माकं देशे बहु समुद्रतटः सन्ति. एतेषु मुम्बै, गोवा, कोच्चि, कन्याकुमारी, विशाखापट्टनम, पुरी तटः अतीव प्रसिद्धाः सन्ति. गोवा तटः विदेशी पर्यटकेभ्यः समधिकं रोचते. विशाखपट्टनम तटः वैदेशिक व्यापाराय प्रसिद्धः. कोच्चि तटः नारिकेल फलेभ्यः ज्ञायते. मुम्बै नगरस्य जुहु तटे सर्वे जना स्वैरम विहरन्ति. चेन्नै नगरे मरीन तटः देशस्य सागरतटेषु दीर्घतमः. उत्तमम्. इतोपि प्रयासं करोतु.
अस्तु इदानीं प्रथमः Sir, the प्रश्नः synonyms come for exam. this time not coming. Okay, I have given you the pattern, no? Sir, synonym and opposite words not coming, sir. Not coming, not coming. Synonyms not. It's synonyms miss. Sir, Sorry, but in final exam it will come, sir. Yes, yes, final exam it will Sir, come. opposite words, sir. No, opposite also not coming. Sir, this exam, sir. This Okay, exam not sir. coming, my dear. अस्तु प्रथमः प्रश्नः जनाः कुत्र स्वैरं विहरन्ति? शिवराज सिंह तोमर. Sir, can I answer, sir? शिवराज सिंह तोमर. जनाः कुत्र स्वैरं विहरन्ति? शिवराज सिंह नास्ति. कः वदति? निखिल वदति वा? वदतु. Sir, I think sir, sorry. Sir, can Nikhil answer, sir? हाँ, वदतु निखिल. Sir, जनाः जुहु तटे स्वैरं विहरन्ति. उत्तमम्, उत्तमं, समीचीनम्. गोवा तटः केभ्यः रोचते? Sir, वदतु. विदेशी पर्यटकेभ्यः सम्यक्. गोवा तटः विदेशी पर्यटकेभ्यः समधिकं रोचते. नारिकेलफलेभ्यः कः समुद्रतटः ज्ञायते? कोच्चि तटः. समीचीनम्. विदेशी व्यापाराय कः समुद्रतटः प्रसिद्धः? अथर्व. वैदेशिक व्यापाराय प्रसिद्धः. उत्तमम्, उत्तमं, समीचीनम्. भारतस्य दीर्घतमः समुद्रतटः कः? मरीना तटः. मरीना तटः. समीचीनं. मरीना तटः कुत्र अस्ति? मरीना तटे. मरीना तटः कुत्र अस्ति? चेन्नई नगरस्य मरीना तटः. अतीव समीचीनम्, अतीव समीचीनम्. इदानीम् एकं क्षणं. स्वैरम्. ईशान् वर्णविभजनं करोतु. स्वैरम्. स प्लस व प्लस आई प्लस र प्लस अम. उत्तमं. अथर्वः. अथर्वः भवान् इदानीं ज्ञायते इति शब्दस्य वर्णविभजनं करोतु. ज्ञायते, sir. ज्ञायते. This one. Sir, where is that word, sir? कोच्चि तटः नारिकेलफलेभ्यः ज्ञायते. Yes, sir. न्यादिकम् आदिकम् यादिकम् आदिकं तादिकम् ए. This is the mistake many of you will do. Sir, Wait. Don't talk in I between. have doubt, sir. Wait. So Okay, Gna sir. is a samyuktakshara, my dear Atharva. So it is the combination of ja adikam nya. Ja adikam nya adikam a. Okay? Okay, sir. Very good. Now can you repeat now how to make jnayate? Sir. Gnadikam adikam No, it is not yadikam gna. For gna first you should have ja. Ja adikam nya adikam a. Okay, sir. That is right. Jadikam yadikam adikam. Very good, very good, very good. Sir, which nya, sir? Cha cha ja ja nya. That Okay, is the sir. fifth Thank you, letter. sir. Okay. Next. Kaha asti? दीर्घतमः इत्यस्य वर्णविभजनं करोतु. कुमारी भारती. दीर्घतमः.
दा ई अधिकम हम्म, घ अधिकम र अधिकम अधिकम आहा. many of you do this mistake. What will happen? Gha will not come first. sir. First ra will come. Da adhikam e adhikam ra adhikam gha. Okay, this is the mistake many of you will do this. Okay, next. कहा अस्ति? I means who? Paras. Paras सर्वे इत्यस्य वर्णविभजनं करोतु. सर्वे. सर्वे. Can I? Please, please. Sir, मानवेंद्र जा करोतु वो. सर्वे. स अधिकम अ अधिकम र अधिकम व अधिकम ए. उत्तमं. Very good, very good, beautiful, good. सम्यक् उक्तवान्.